आत्मने नमः। अथ त्रयोदशोऽध्यायः। श्री भगवानुवाच। इदं शरीरं कांतेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहु क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् सूत्रपदैश्चैव हेतुमभिर्विनिश्चितैः। महाभूतान्यहंकारो बुद्धिरव्यक्तमेव च। इन्द्रियाणि दशैकं च चेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं संघाताश्चेतना धृतिः। एतत्क्षेत्रं समासेन सविकार आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रह। इन्द्रियार्थेषु वैराग्य मनहंकार एव च। जन्म मृत्यु जरा व्याधि सक्तिरन भीष्मंगः पुत्रदार विहादिषु। नित्यं च समचित्तत्व मिष्टानिष्टोपपत्तिषु। मयि चानन्ययो ज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्त मज्ञानं यदतोऽन्यथा। ज्ञेयं यत्तत्प्रवक्ष्यामि
सत्तं न सदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षि शिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावित्यतिष्ठति सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृच बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात्तदवीज्ञेयं दूरस्थं चान्तिके च अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृच तज्ज्ञेयं ब्रह्मविष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकाराश्च गुणाश्चैव विद्धि प्रकृतिसंभवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजाङ्गुणा कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः पर एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवं जानन्तः
पश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम् न हि नास्त्यात्मनात्मानं ततो याति पराङ्गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानमकर्तारं स पश्यति यदा भूत पृथक् भाव मेतस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पाद्यते तदा अनादित्वान् निर्गुणत्वात् परमा यथा सर्वगतं सौक्ष्णा दाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्के कृत्स्नं लोकमिमं रवि क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेव मन्तरं ज्ञानचक्षुषा प्रकृतिमोक्षं च ये विदुयान्ति ते परम् ये विदुयान्ति ते परम् ॐ तत्सत् श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशः।